सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्याम् निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वं यत्तत् पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्तेव पुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यदाच्छादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसु भगतमे निर्मल ब्रह्मसिन्धौ। कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं ध्युत्वा दधासि स्वमहिमविभवाकुण्ठा वैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधरललितकलायावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम्। लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ। कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजा मिथ्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने। नो चेज्जीवा कथं वा मधुरतरमिदं पद्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवोढीद्रुममभिलषति व्यर्थमर्थे व्रजोऽयम्। कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषा दैश्वर्यावीशते तन्ये जगति परजने स्वात्मनो भीश्वरस्त्वं। त्वयि उच्चैरारमन्ते प्रतिपदमधुरे चेतनास्फीतभाग्यास्त्वं चात्मा रामये वेक्यतुलगुणगणाधार शौरे नमस्ते। ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम्। अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वा
दिव्यस्पर्धि किरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटलश्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदाशङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनी मालम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञका प्रेमस्थैर्यमयाद चापलबलाच्चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरे यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जना तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञतानवसुधानिष्यन्दसन्दोहनं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यपि शीतवाष्पविसरैरानन्दमूर्च्छोद्भवै एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलं यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मला बोधे भक्तिपथेऽथवाप्युचितता मायान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्मात्यमन्ये पुनश्चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरे त्वद्भक्तिस्तु कथारसामृगझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्केशतस्तन्वती सद्यः सिद्धिकरी जयत्यै निभोसैवास्तु मे त्वत्पदा प्रेम प्रौढिरसाद्रता धृततरं वातालयाधीश्वरा त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्केशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभोसैवास्तु मे त्वत्तदा प्रेम प्राभिरसादता धृततरं वातालयाधीश्वरा
मुदभरसिन्धो निपतिता स्मरन्तो रूपं ते वरद कथयन्तो गुणकथा चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममु नहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेत्यनासक्तं चित्तं भवति बत विष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नामनिवः नहं गायं कुहचन विवत्स्यामि विजने कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृता मदीयक्लेशौघप्रशमनदशा नाम कीयति न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिता भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखा चरन्तीश स्वैरं सततपरिनिर्भातपरचि सदानन्दाद्वैत प्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमये दशेशक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचो भवेन्मिथ्या प्रख्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिला महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान्मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधि प्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनो भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां खं सदमना किमुक्तैर्भूयोभिस्तव हि करुणायावदुदिया दहं तावद्देव प्रहितविविधार्थ प्रलपितः पुरः कृप्ते पादे वरद तव नेष्यामि दिवसा यथाशक्ति क्लक्तं नतिनुति निषेवा विरचयन् सान्द्रानन्दा
तत्त्वावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम् ये ते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्त्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्तेव पुरिति बहुशः श्रूयते व्यासवाक्यं तत्स्वच्छत्वाद्यदाच्छादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्मसिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं ध्युत्वा दधासि स्वमहिमविभवाकुण्ठा वैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकलायावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजा मिथ्येवं पूर्वमालोचितमजितमया नैवमद्याभिजाने नो चेज्जीवा कथं वा मधुरतरमिदं पद्वपुश्चित्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवोढीद्रुममभिलषति व्यर्थमर्थे व्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषा दैश्वर्यावीशते तन्ये जगति परजने स्वात्मनो भीश्वरस्त्वं त्वयि उच्चैरारमन्ते प्रतिपदमधुरे चेतनास्फीतभाग्यास्त्वं चात्मा रामये वेद्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वाताकार
सूर्यस्पर्धि किरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटलश्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदाशङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनी मालम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञका प्रेमस्थैर्यमयाद चापलबलाच्चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरे यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जना तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञतानवसुधानिष्यन्दसन्दोहनं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यपि शीतवाष्पविसरैरानन्दमूर्च्छोद्भवै एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलं यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मला बोधे भक्तिपथेऽथवाप्युचिततामायान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्मात्यमन्ये पुनश्चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरे त्वद्भक्तिस्तु कथारसामृगझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्केशतस्तन्वती सद्यः सिद्धिकरी जयत्यै निभोसैवास्तु मे त्वत्पदा प्रेम प्रौढिरसाद्रता द्रुततरं वातालयाधीश्वरा त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्केशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभोसैवास्तु मे त्वत्तदा प्रेम प्राभिरसादता द्रुततरं वातालयाधीश्वरा
पठन्तो नामानि प्रमदभरसिन्धो निपतिता स्मरन्तो रूपं ते वरद कथयन्तो गुणकथा चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममु नहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेत्यनासक्तं चित्तं भवति बत विष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नामनिवहा नहं गायं कुहचन विवत्स्यामि विजने कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृता मदीयक्लेशौघप्रशमनदशा नाम कीयति न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिता भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखा चरन्तीशस्वैरं सततपरिनिर्भातपरचि सदानन्दाद्वैत प्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमये दशेशक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचो भवेन्मिथ्या प्रख्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिल परितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिला महानन्दाद्वैतं दिशति किमत प्रार्थ्यमपरम् विधूय क्लेशान्मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधि प्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनो भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां खं सदमना किमुक्तैर्भूयोभिस्तव हि करुणायावदुदिया दहं तावद्देव प्रहितविविधार्थ प्रलपिता पुरः कृप्ते पादे वरद तव नेष्यामि दिवसा यथा शक्ति व्यक्तं नतिनुति निषेवा विरचयन् ఓం నమో నారాయణాయ. మీరు
దీర్ఘకాలిక ఆరోగ్య సమస్యలతో బాధపడుతున్నారా? మందులు వాడినా ఫలితం లేదా? అయితే ఈ ఒక్క మంత్రం మీకోసం. తీవ్రమైన పక్షవాతం, నరాల నొప్పితో కదలలేని స్థితిలో ఉన్న ఒక కవి కేవలం 100 రోజుల్లో ఎలా పూర్తిగా కోలుకున్నాడో తెలుసా? శ్రీ మహావిష్ణువు అనుగ్రహం కోసం రోగాలన్నింటినీ నయం చేసే అత్యంత శక్తివంతమైన నారాయణీయం దశకం విశిష్టత ఇప్పుడు చూద్దాం. కలియుగంలో భగవంతుణ్ణి ప్రసన్నం చేసుకోవడానికి, మన ఆరోగ్య బాధలను దూరం చేసుకోవటానికి ఎన్నో స్తోత్రాలు ఉన్నాయి. వాటిలో అత్యంత మహిమాన్వితమైనది శ్రీమన్నారాయణీయం. దీనిని కేరళకు చెందిన మహాకవి మేల్పత్తూరు నారాయణ భట్టతిరి రచించారు. ఆయన తీవ్రమైన వాతరోగంతో, పక్షవాతంతో బాధపడుతూ నడవలేని స్థితిలో గురువాయూరు శ్రీకృష్ణుని సన్నిధికి చేరుకున్నారు. అక్కడ ప్రతిరోజు 10 శ్లోకాల చొప్పున, ఒక దశకం చొప్పున 100 రోజుల్లో 100 దశకాలను పూర్తి చేశారు. ఆఖరి రోజున భగవంతుని దివ్య దర్శనం లభించి ఆయన రోగం పూర్తిగా మాయమైపోయింది. ఈ నారాయణ దశకాలను పఠించడం లేదా వినడం వల్ల కలిగే అద్భుత ప్రయోజనాలు ఇవే. ఎటువంటి దీర్ఘకాలిక వ్యాధులైనా, మానసిక ఒత్తిళ్లైనా క్రమంగా తొలగిపోతాయి. మొదటి దశకం మరియు 87వ దశకం కుచేలోపాఖ్యానం చదవడం వల్ల దరిద్రం తొలగి సంపదలు పెరుగుతాయి. అనుకున్న పనులలో అడ్డంకులు తొలగి ఉద్యోగ వ్యాపారాలలో విజయం లభిస్తుంది. సంతాన గోపాలం 88వ దశకం పారాయణం చేయడం వల్ల మంచి సంతానం కలుగుతుంది. నారాయణీయంలోని వందలాది శ్లోకాలలో రోగ నివారణకు అత్యంత ముఖ్యమైన మంత్రంగా 8వ దశకంలోని 13వ శ్లోకాన్ని భావిస్తారు. ప్రతిరోజు ఉదయం లేదా సాయంత్రం ఈ శ్లోకాలని కనీసం 11 లేదా 18 సార్లు భక్తితో పఠించండి. ఓ గురువాయూరు పురవాసుడైన శ్రీ మహావిష్ణువా, అనంతమైన మహిమలు గల పరబ్రహ్మ స్వరూపుడా, బ్రహ్మదేవుణ్ణి సృష్టించి విశ్వాన్ని నడిపిస్తున్న ఓ స్వామి, దయచేసి నా రోగాలన్నింటినీ సమూలంగా నివారించి నన్ను కాపాడు. ఈ శ్లోకాన్ని మీ ఇంట్లో నిత్యం స్మరించుకోండి. సంపూర్ణ ఆరోగ్యాన్ని పొందండి. మరిన్ని ఆధ్యాత్మిక విషయాల కోసం మన ఛానల్ని ఇప్పుడే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఓం నమో నారాయణాయ.